श्रीराम स्तोत्रम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आर्तानाम् आर्तिहन्तारं भीतानां भीतिनाशनं दिशतां कालदण्डं तं रामचन्द्रं नमाम्यहम् नमः कोदण्डहस्ताय सन्धिकृतसराय च खण्डिताखिल दैत्याय रामायापन्निवारिणे अग्रत रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः अग्रतः कृष्णतश्चैव भास्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ सन्नद्धः कवची खड्गी चापबाणतरो युवा गच्छन् ममाग्रतो नित्यं राम